सर्वाः स्वस्त्यक्षताः पान्तु सर्वाः स्वस्ति सर्वाः पान्तु पुष्पाणि पुष्पाणि पान्तु। ॐ भवद्भिरनुज्ञातः ज्ञानं वाचयिष्ये वाच्यताम्। ॐ भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि। ॐ भगवानेव स्वनीयां यस्वरूपस्थितिप्रवृत्तिश्वसेकदैकरसेन अनेनात्मना स्वार्थसकर्तृभावेन स्वकीयकल्याणतम अग्नोपादराराधनं करिष्ये। ॐ भगवान् वासुदेव वर्धतां भगवान् सङ्कर्षण प्रद्युम्न अनिरुद्ध पुरुष सत्य अच्युत अनंत वर्ततां वेदां शान्तिरस्तु। ॐ शुद्धयेस्तु परो देवो वासुदेवोऽस्तु शुद्धये सङ्कर्षण शुद्धयेस्तु प्रद्युम्नश्चास्तु शुद्धये अनिरुद्ध केशवश्च श्रीमन्नारायणस्तथा माधवशुद्धये चास्तु गोविन्दशुद्धये तदा मुख्यमेकायिनं प्रोक्तं पुण्याहं दीक्षितोत्तमैः वाचयित्वा वेद्यस्वामात्मानं प्रेक्षयेत् पुराः। ॐ पूर्वं सङ्कल्पितप्रकारेण नक्षत्रं भवन्तो भवन्तो। ॐ कर्मणे स्वस्ति कर्मणे स्वस्ति यत्पुणे स्वस्ति। ॐ यत्पुण्यं नक्षत्रं तद्भक्तर्वीतोपव्युषं यथा वै सूर्यबुधेति अथ नक्षत्रं नैति तावद् यत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वीत यत्कार्ये स्यात् पुण्याः एव कुरुते। पूर्वोक्तसङ्कल्पितप्रकारेण स्वस्तिं भवन्तो ब्रुवन्तो। कर्मणे स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्य अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। पूर्वोक्तसङ्कल्पितप्रकारेण वृद्धिं भवन्तो कुर्वन्तु। कर्म रुध्यतां कर्म रुध्यतां कर्म रुध्यताम्। ॐ वृद्ध्या स्वामीर्नमो वृद्ध्या मित्रं भूतं मित्रभूयं नो अस्तु। अनुराधान् हविषा वर्धयन्तः शतं जीवेन शरदः समीराः। ॐ भूः ॐ भुवः ॐ स्वः। ॐ पवमानस्वर्जनः पवित्रे विचर्षणिः यः पोतासपुनातमापन्तु देव जनाः। पुनन्तमनमोदियावनन्द विश्व आजनः जातवेद पवित्रेण पवित्रेण विनाहिना शक्रेण देवदीक्षगत अग्ने कृत्वा कृते गुम्भनो यत्तेन वित्तवर्चसि अग्मदेन पुनीमहे उदाभ्यां देवसहिता पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागाते यश्वैमह्येस्तनुवो वीतपुष्टाः तया वदन्तस्य तमाद्येषोपजग्स्यामजगयोरयेना वैश्वानरो रश्मिभिर्वादनात् पादप्राणेन शिरोमयो भूः उदावरे रावणेदानुहत्तस्सवितस्त्रिभिः वर्षिष्ठैर्देवमण्डभिः अग्ने दक्षैः पुनाहिवायेन देवा अपुनदा एनापो दिव्यङ्कशः तेन दिव्येन ब्रह्मः पावमान्यः पुनन्दमा प्राजापत्यं पवित्रं शतोऽध्यानबन्धरन्मयं भोगं ब्रह्मपुरेण इन्द्रस्य नीति सह वा सोमस्वस्यावरस्य नीचा यमो राजा प्रवणाभिपुनापुना जातवेदामोधयं जापुनात् तच्छंयोरागुणेनहे गातुं यज्ञाय गातुं यज्ञरतये दैवी स्वस्तिरस्त्रः स्वस्तिर्मानुषेभ्यः ऊर्जं च गातुमे शिवं शन्नो हस्तद्युपदे शन्तु दुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधूतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सर्वस्ता सर्वान् गृहीत्वा तान् करकोपरिविन्यस्य तान् करकोपरिविन्यस्य साक्षात् अर्घ्यजलं कर्कजलेन सिञ्चिन्। ॐ अतः शान्तिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्याभिसमृद्धिरस्तु। ॐ अखण्डव्यवसायाभिवृद्धिरस्तु अखण्ड उद्योगाभिवृद्धिरस्तु आलयाभिवृद्धिरस्तु ग्रामाभिवृद्धिरस्तु सकल अभिवृद्धिरस्तु। आग्नेयां यत्पावं तत्प्रतिहतमस्तु सर्वसम्पदमस्तु सर्वशोभनमस्तु। साक्षात् अर्घ्यजलं करकजलेन सिञ्चिन्। ॐ आस्थानानि देशानि सहस्रबाहुः। वरेण्यनामा विरजांसि नाम तेभ्यो नमस्ते मधुसूदनाय तत्राभिमानं परिरक्षयन्तं प्राच्छां दिशि वासुदेवो मार्जयतात् दक्षिणायां सङ्कर्षणो मार्जयत् ऊर्ध्वायां सङ्कर्षणो मार्जयतात् महापुरुषो महानारायणो मार्जयतात्।